साम्राट् अशोकः स्वस्य उत्तराधिकारित्वेन कमपि अनिश्चित्य एव राजा बिन्दुसारः दिवङ्गतः। पितुः मरणवार्तां श्रुत्वा अपि तक्षशिलास्थः सुषेणः झटिति न प्रस्थितवान्। अशोकः तु विलम्बम् अकुर्वन् ससैन्यं पाटलीपुत्रं प्रति आगतवान्। मारयितुम् उद्युक्तान् षड् अपि सहोदरान् यमसदनं प्रति प्रेषयित्वा अशोकः ज्येष्ठानाम् अपेक्षां पुरस्कुर्वन् पितुः चितायाम् अग्निस्पर्शं कृतवान्। सर्वरीत्या अपि योग्यः युवराजः अशोकः एव राजा स्यात् इति निश्चित्य पट्टाभिषेकं निर्वर्तयितुम् उत्साहं प्रदर्शितवन्तः। तदनन्तरं बिन्दुसारस्य दिवङ्गतेः कारणतः दुःखसागरे निमग्नाः प्रजाः राजकुमाराणाम् अपि मरणवार्तां श्रुत्वा नितरां शोकाकुलाः जाताः। किन्तु राजकुमाराणां मरणस्य कारणं तेषां दुष्टप्रवृत्तिः एव न तु अन्यत् इति यदा प्रजाभिः ज्ञातं तदा तासां राजकुमारविषयकं दुःखं किञ्चित् उपशान्तं जातम्। राजकुमाराणां व्यवहारस्य विषये विषादः प्राप्तः जनैः। मध्यरात्रसमये प्रधानमन्त्री अशोकाय राज्याधिकारं समर्पितवान्। अशोकः कर्तव्यबुद्ध्या शासनसूत्राणि तु गृहीतवान्, किन्तु राजकिरीटं न धृतवान्। एतस्मिन् विषादमये परिसरे पट्टाभिषेकं न अङ्गीकरोति मम मनः, अतः पट्टाभिषेकः मास्तु इदानीम् इति उक्तवान् सः। मन्त्रिणः सेनाप्रमुखाः च अशोकस्य अभिप्रायं पुरस्कृतवन्तः, तं प्रशंसितवन्तः, किन्तु तेषां मनः निश्चिन्तं तु न आसीत्। तक्षशिलास्थः सुषेणः यदा कदाचित् अपि आक्रमणं कृत्वा दौर्जन्यं प्रदर्शयेत् इति आतङ्कम् आसीत् सर्वेषां मनसि। तक्षशिलास्थः सुषेणः नर्तक्योः वचने विश्वासं कुर्वन् अशोकः इतोपि शय्यातः उत्थातुम् अशक्नुवन् अन्तिमदिनानि गणयन् अस्ति इति भावयित्वा निश्चिन्ततया स्थितवान् आसीत्। अत्रान्तरे सुषेणस्य माता अपरं पत्रं प्रेषितवती। पत्रे लिखितम् आसीत्, भवतः पितृपादाः दिवङ्गताः। भवान् इदानीं पाटलीपुत्रं प्रति मा आगच्छतु इति। एतत् पत्रं पठित्वा सुषेणः क्षणकालं दिग्भ्रान्तः। पत्रम् आनीतवन्तं दूतं महता क्रोधेन दृष्टवान् सः। महाराजस्य बिन्दुसारस्य दहनसंस्कारात् पूर्वं यत् युद्धं प्रवृत्तं, राजकुमाराणां मरणं यत् सञ्जातम्, अनन्तरम् अशोकः अधिकारसूत्राणि गृहीतवान् यत् तत् सर्वं विस्तरेण निवेदितवान् सः दूतः। हा हन्त, महत् अन्याय्यं प्रवृत्तम्। सः दासीपुत्रः इतः परं सजीवं न तिष्ठेत्। मम खड्गः एव तस्य शिरसः छेदं करिष्यति। अद्यैव पाटलीपुत्रं प्रति प्रस्थातव्यम्। कः तत्र? सेनापतिः आनीयताम् इति उच्चस्वरेण उक्तवान् सुषेणः। इदानीं तत्र न आगन्तव्यम् इति सूचितवती अस्ति खलु महाराज्ञी इति स्मारितवान् सः दूतः। आये आलं निषेधवचनेन इति उक्त्वा तं दूतं कोपेन प्रहृत्य, मम वचनं विरुध्य व्यवहरतः भवतः कियद्धार्ष्ट्र्यम्। माम् एव मगधसाम्राज्यस्य उत्तराधिकारिणं कर्तुम् इष्टवान् आसीत् खलु महाराजः। दहनसंस्कारकाले कारणान्तरेण मया न उपस्थितं चेदपि मम सिंहासनाधिकारः कथं वा लुप्येत। मम पितुः आशयं विरुध्य कृतः व्यवहारः कथं वा न्याय्यः स्यात्। इदानीं यत् प्रवृत्तं तस्य मूलकारणं सः धूर्तः भल्लाटकः एव। अतः सः एव आदौ मम खड्गस्य आहुतिः स्यात् इति वदन् सुषेणः आसनात् उत्थितवान्। युवराजः सुषेणः तक्षशिलातः पाटलीपुत्रं प्रति ससैन्यं प्रस्थितः अस्ति इति वार्तां श्रुत्वा प्रधानमन्त्री सेनाधिपतिप्रभृतयः सर्वे चिन्ताक्रान्ताः जाताः। इति कर्तव्यं निर्णेतुम् अशोकः तौ स्वसमीपम् आनायितवान्। मन्त्रालोचनभवने सर्वे मन्त्रिणः अपि सम्मिलिताः।
तान् उद्दिश्य अशोकः सुषेणः ससैन्यं प्रस्थितः अस्ति इति वार्ता भवद्भिः सर्वैः श्रुता स्यात् एव। इदानीं किं करणीयम् इति अभिप्रयन्ति भवन्तः इति पृष्टवान्। तच्छ्रुत्वा कोऽपि किमपि न उक्तवान्। निःशब्दस्थितिं निवारयन् अशोकः एव पुनः उक्तवान् गाम्भीर्यस्वरेण, मित्राणि, मौनाश्रयणार्थं न एषः समयः। मगधसाम्राज्यस्य श्रेयोभिलाषिणः भवन्तः अभिप्रायकथनार्थम् अत्र निमन्त्रिताः सन्ति इति। प्रभो, शत्रुः यदा आक्रमणं करोति तदा राज्ञा कीदृशः निर्णयः आश्रीयते इति तु विदितम् एव भवता। महाराजपदे तिष्ठता भवता एव इदानीं निर्णयः श्रावणीयः। भवतः निर्णयः सम्मतः अस्माकं सर्वेषाम् इति वदन् प्रधानमन्त्री परितः दृष्टिं प्रसारितवान्। युद्धम् एव युक्तम् इति उक्तवन्तः अन्ये मन्त्रिणः अपि। भवताम् अभिप्रायः कृतज्ञतापूर्वकं स्वीक्रियते मया, किन्तु मम आशयः भवताम् अभिप्रायात् किञ्चित् भिन्नः अस्ति। सुषेणाय एकम् अवकाशं दातुम् इच्छामि अहम् इति उक्तवान्। तन्नाम इति कुतूहलेन पृष्टवान् प्रधानमन्त्री। सुषेणः शान्ततया यदि प्रतिगमनम् अङ्गीकुर्यात् तर्हि इदानीम् इव अग्रे अपि सः राजप्रतिनिधित्वेन तक्षशिलायां तिष्ठतु इति मम आशयः इति उक्तवान् अशोकः। राजप्रतिनिधित्वेन स्थितिः नाम भवतः अधीनत्वस्य अङ्गीकारः। एतत् सर्वथा न इच्छेत् सुषेणः। सः इतः प्रतिगच्छेत् चेत् अपि अल्पे एव काले स्वातन्त्र्यार्थं प्रयत्नं कुर्यात्। तथा चेत् अन्ये अपि अमार्गम् अनुसरेयुः। तेन राज्ये अशान्तिः प्रसृता भवेत् इति उक्तवान् कश्चन मन्त्री। प्रधानमन्त्री क्षणकालस्य चिन्तनस्य अनन्तरम् उक्तवान्, मन्त्रिवर्यस्य वचनं न अतिशयोक्तिः इति भाति ममापि। तदीया ऊहा युक्ता एव अस्ति। राज्ञः आशयः अपि उदात्तः अस्ति। सुषेणः विना विरोधं तक्षशिलां प्रति गमनं यदि अङ्गीकुर्यात् तर्हि राजप्रतिनिधित्वस्य अनुवर्तनार्थम् अवकाशदानेन न कापि क्षतिः। तक्षशिलां प्रति गतः सः यदि स्वतन्त्र्यार्थं प्रयत्नं कुर्यात् तर्हि यथोचितं क्रमं वयं तत्काले आश्रयितुं शक्नुयाम एव इति। एवं तर्हि एतं विषयं वयं कथं सुषेणं ज्ञापयेम इति पृष्टवान् अशोकः। तत्कार्यम् अहमेव करिष्यामि। नगरात् बहिः वितानं निर्माय तोरणैः तत् अलङ्कृत्य हारं गृहीत्वा सुषेणस्य स्वागतं व्यवहरिष्यामि। मया सह निरायुधाः द्वित्राः ज्येष्ठाः भवेयुः। आयुधस्थः सैनिकः कोऽपि न भवेत्। एतस्य दर्शनात् सुषेणः अवगच्छेत् यत् वयं शान्तिं निरीक्षमाणाः स्मः, न तु युद्धम् इति। यदा सः मत्समीपम् आगमिष्यति तदा अहं मालार्पणं कृत्वा भवदीयम् अभिप्रायं विशदीकरिष्यामि इति उक्तवान् प्रधानमन्त्री। भवतः धैर्योत्सुकतां विवेकितां च अहम् अभिनन्दामि, किन्तु प्रधानमन्त्रिणः भवतः प्राणापायसम्भावना मयि अधीरतां जनयति इति उक्तवान् अशोकः। मया आरप्स्यमाणे कार्ये अपायस्य सम्भावना अस्ति इति तु सत्यम् एव, किन्तु मम मारणात् युवराजवर्यः न किमपि साधयेत्, प्रत्युत मृत्युम् एव स्वागतीकुर्यात्। एषः विवेकः तस्य स्यात् एव इति अहं भावयामि। मगधसाम्राज्यस्य रक्षणार्थं शान्त्यर्थं च अहं मम प्राणान् सहर्षं पणीकरिष्यामि इति उक्तवान् प्रधानमन्त्री। तदा अशोकः श्लाघनापूर्वकम् उक्तवान्, भवतः राजभक्तिः नितरां श्लाघनीया। एतस्मिन् साहसे भवान् विजयशाली भवतु इति आशास्महे इति। यावत् सुषेणः नगरसमीपम् आगतवान् तावता प्रधानमन्त्री भल्लाटकः मालाहस्तः द्वारसमीपे स्थितवान् आसीत्। दूरात् एव सुषेणं दृष्ट्वा सः हस्तौ उन्नीय मालां प्रदर्शयन्
स्वागतं व्याहृतवान्। सुषेणः एतद्दृष्ट्वा क्षणकालम् आश्चर्यचकितः। अनन्तरं सः महता कोपेन आये अधमाधम अत्र उपस्थितः अस्ति वा भवान् इति वदन् खड्गम् उन्नीतवान्। युवराजवर्य अलं साहसेन अलम् अविवेकेन इति प्रधानमन्त्री यावत् किमपि वदन् आसीत् तावता सुषेणस्य खड्गः तदीयं शिरः कर्तयित्वा भूमौ अपातयत्। दुर्गभित्तेः पार्श्वे स्थितस्य भवनस्य उपरि स्थित्वा सर्वं परिशीलितवान् कश्चन दलपतिः युद्धार्थम् आज्ञां कृतवान्। तत्समनन्तरम् एव दुर्गतः निर्गतः अशोकसेनाप्रवाहः सुषेणं तत्सैन्यं च आवृत्य अतिष्ठत्। अतः सुषेणः पदमात्रम् अपि अग्रे गन्तुं न शक्तवान्। प्रधानमन्त्रिणः पुत्रः यश्च दलपतिः अपि आसीत् अग्रे गत्वा सुषेणस्य शिरच्छेदं कृतवान्। एतद् दृष्ट्वा नितरां दिग्भ्रान्ताः तक्षशिलायाः सैनिकाः शरणं गताः। अग्रिमे काले ते क्षमायाचनां कृत्वा मगधसैन्ये विलीनाः जाताः। शान्तिस्थापनार्थं निरायुधः सन् गत्वा मरणं प्राप्तवतः प्रधानमन्त्रिणः भल्लातकस्य विषये अशोकेन विशेषदुःखं प्रकाशितम्। शासनभारनिर्वहणार्थं सः रथगुप्तनामकं प्रधानमन्त्रिस्थाने नियुक्तवान्। शत्रवः निर्मूलाः जाताः इत्यतः मगधसाम्राज्ये शान्तिः स्थिरा जाता। प्रजानाम् अल्पः अपि क्लेशः यथा न स्यात् तथा राज्यपरिपालनं कृतवान् अशोकः। प्रजापालनविषये राजा अशोकः पितामहं चन्द्रगुप्तम् अपि आतिशेते इति जनाः परस्परं वदन्ति स्म। अशोकस्य पट्टाभिषेकार्थं ज्योतिषिकैः उत्तमः मुहूर्तः निश्चितः, किन्तु पट्टाभिषेकस्य निर्वर्तने काचित् समस्या सर्वान् बाधते स्म। विदिशा बौद्धमतावलम्बिनी आसीत् इत्यतः आस्थानपुरोहितः तस्याः मगधसाम्राज्ञीत्वम् अङ्गीकर्तुं सिद्धः न आसीत्। मतान्तरस्वीकारे विदिशायाः आदरः न आसीत्। अन्यच्च सा नितराम् अस्वस्था आसीत् इत्यतः वैद्यः तां सूचितवान् आसीत् यत् तया दूरप्रयाणं न करणीयम् इति। एतत्कारणतः पट्टाभिषेकः यदि न क्रियते तर्हि तत् अपि क्लेशाय भवति स्म। एतादृशः शुभमुहूर्तः अग्रिमेषु 5 वर्षेषु न प्राप्स्यते इति उक्तवान् आसीत् आस्थानपुरोहितः। साम्राज्ञीं विना पट्टाभिषेकोत्सवस्य निर्वर्तनं तु अशास्त्रीयं भवति स्म। एतत् सर्वं पर्यालोच्य नूतनः प्रधानमन्त्री रथगुप्तः अशोकसमीपं गत्वा प्रभो, भवतः कौटुम्बिकजीवनस्य विषये मया यत् उच्यते तत् औद्धत्यात् स्यात् कदाचित्, तदर्थं क्षन्तव्यः अहम्। महाराज्ञ्याः विदिशादेव्याः आरोग्यम् उत्तमं नास्ति इति तु ज्ञातम् एव। सा स्वपुत्रं युवराजं महेन्द्रं बौद्धमतसिद्धान्तान् एव बोधयन्ती अस्ति। युद्धे अनासक्तः युवराजः कथं वा विशालं साम्राज्यं रक्षितुं समर्थः भवेत्? राज्यं वीरभोग्यम् इति वचनं भवता अश्रुतपूर्वं तु न। अतः मम तु भासते यत् राज्यस्य हितं मनसि निधाय भवता अन्या काचित् राजकुमारी परिणीतव्या इति। एवं करणम् एव उत्तराधिकारिसमस्यां परिहरेत् इति निवेदितवान्। अशोकः प्रधानमन्त्रिणः एतं प्रस्तावं निराकृतवान्। एतं विषयं ज्ञातवती विदिशादेवी कदाचित् अशोकाय यशद्वारा वार्तां प्रेषितवती। मम आरोग्यं नितरां क्षीणम् अस्ति। एतादृशी अहं महाराज्ञीपदस्य भारं निर्वोढुं सर्वथा असमर्था अस्मि। अतः अन्या योग्या राजकुमारी तत्र भवता परिणीतव्या इति मम अपेक्षा। श्रेयस्करीं एताम् अपेक्षां भवान् न उपेक्ष्येत इति भावयामि अहम् इति।
एतदनन्तरम् अशोकः अन्यविवाहप्रस्तावम् अङ्गीकृतवान्। ततः आनन्दमित्रां परिणीतवान् सः। अल्पे एव काले ज्योतिषिकैः निश्चिते मुहूर्ते पट्टाभिषेकमहोत्सवः अपि सवैभवं सम्पन्नः। अशोकः विदिशां तस्याः अपत्यद्वयं च विस्मर्तुं सर्वथा न शक्तवान्। पत्नीपुत्राणां विषये चिन्तयन् सः राज्यपरिपालनविषये अपि क्वचित् अनासक्तिं प्रदर्शयति स्म। अशोकस्य स्थितिं दृष्ट्वा कदाचित् प्रधानमन्त्री सेनाधिपतिना सह समालोचितवान्। अस्माकं राजा ज्येष्ठपत्न्याः विदिशायाः विषये आधिक्येन चिन्तयन् राज्यपरिपालनविषये औदासीन्यं प्रदर्शयन् अस्ति। यदि एवम् एव स्थितिः अनुवर्तेत तर्हि अग्रे कदाचित् सः सिंहासनं परित्यज्य उज्जयिनीं गत्वा प्रशान्तजीवनं यदि यापयेत् तर्हि अपि न तत्र आश्चर्यम्। अतः राज्यपरिपालने तस्य आसक्तिः यथा स्यात् तथा करणम्। युद्धोत्साहः अधिकारप्रेम च तस्मिन् जागरितं यथा स्यात् तथा विधानं च अस्माकं कर्तव्यम्। युद्धे जयः प्राप्तः चेदेव राजानः आनन्दोत्साहवन्तः भवन्ति। शत्रुराज्यस्य जयात् सः आनन्दः प्राप्यते सः भवति खलु सदापि अपूर्वः इति। भवतः अभिप्रायः युक्तः एव अस्ति। योग्यं कालं विचिन्त्य महाराजे शासनकाङ्क्षायाः जागरणं तु अवश्यं करणीयम् एव इति उक्तवान् सेनाधिपतिः। तस्मिन् एव समये वार्ता प्राप्ता यत् कलिङ्गराजः उत्तराधिकारिणम् अनिश्चित्य एव मरणं प्राप्तवान् इति। केचन अधिकारिणः एव तत्र शासनभारं निर्वहन्तः आसन्। कदाचित् सायंकाले प्रधानमन्त्री उद्याने विहरतः अशोकस्य समीपम् आगत्य, प्रभो, चन्द्रगुप्तवर्येण बिन्दुसारवर्येण च यत् जेतव्यम् इति सङ्कल्पितम् आसीत्, यस्य जयार्थं कृताः प्रयत्नाः विफलाः आसन्, तत् कलिङ्गराज्यम् इदानीं राजविहीनम् अस्ति। दूरस्थद्वीपेषु अपि स्ववाणिज्यव्यवहारः विस्तारितः आसीत् तेन देशेन। स च देशः सुसमृद्धः अस्ति अपि। बहूनां राज्ञां मैत्री अपि सम्पादिता आसीत् तत्रत्य राजेन। अतः तस्य अजेतव्यम् आसीत् अद्यावधि। किन्तु इदानीं तत्र राजविहीनता अस्ति। नायकरहितस्य देशस्य जयः न कष्टाय। अतः कलिङ्गं जेतुम् इदानीं सुवर्णावकाशः प्राप्तः अस्ति इति निवेदितवान्। अत्रान्तरे सेनाधिपतिः अपि तत्र आगत्य प्रधानमन्त्रिणः आशयं समर्थितवान्। अशोकः प्रत्युत्तरं किमपि न दत्तवान्। मौनेन चिन्तयन् स्थितवान् सः। अस्माकं सैन्येन बहोः कालतः युद्धम् एव न कृतम्। एतादृशी एव स्थितिः यदि अनुवर्तेत तर्हि सेना अलसा निष्क्रिया च भवेत्। सैन्यं तदा तदा युद्धशिक्षणं प्राप्नुवत् स्यात्। अन्यथा कालान्तरे स्वदेशस्य रक्षणे अपि असमर्थं भवेत् तत् इति उक्तवान् सेनाधिपतिः। अस्तु तावत्, कलिङ्गम् उद्दिश्य गमनार्थं सेनां सज्जीकुर्वन्तु भवन्तः। प्रस्थानसन्नाहाः अपि यथायोग्यं भवन्तु। अस्मात् गूढचराः आदौ कलिङ्गदेशं गत्वा तत्रत्य सेनाबलस्य विवरणं सङ्गृहीत्य आगच्छन्तु। तत्रत्य सेनाबलस्य विवरणं सङ्गृह्य आगच्छन्तु। तत्रत्येषु शासननिरतेषु अधिकारिषु परस्परसन्देहः यथा उत्पद्येत तथा अपि कश्चन प्रयत्नः करणीयः इति सूचितवान् अशोकः। यथा ज्ञापयति प्रभुः, भवतः आज्ञायाः अनुगुणं सर्वविधाः सन्नाहाः अपि करिष्यन्ते इति उक्तवान् प्रधानमन्त्री। ततः जेत्रयात्रार्थं मगधसाम्राज्ये बहुविधाः सन्नाहाः आरब्धाः। अनुवर्तते।